एवं सर्वमुर्वी अरुणिमनिमग्नां स्मरति यः भवन्तस्य त्रस्य गणहरिणशालीननयना सहोर्वश्य वश्य कतिगतिर्गीर्वाणगणिका मुखं बिन्दुं कृत्वा कुजयुगमदस्तस्य तदलो अरातं जायेजो हरमहिषिते मन्मथकलां ससत्य संक्षोभं नयति वनिता इत्यतिलघु त्रिलोकीमप्याशु भ्रमयति रवीन्द्रस्तनयुगा किरन्तीमङ्गेभ्यः किरणरिपुरम्बामृतरसं हृदेकामादर्ते हिमकरशिलामूर्तिविमयः ससर्पाणां दर्पं शमयति शकुन्तादिपैव जलपृष्ठादृष्ट्य सुखयति सुधाधारसिरया तटिल्लेखातन्वीं सवनशशिवैश्वानरमयीं निषण्णां षण्णामा विहरिकमलानां तव कलां महापद्माटव्यां भुजगमलमायेन मनसा महान्तः पश्यन्तो ददति परमालातलवली भवानि त्वं दासे मयि वितर दृष्टिं सकरुणां इति स्तोत्रं वाञ्छन् तदयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवी मुकुन्द ब्रह्मेन्द्र स्फुटमकुटलीलाधिकपदां परावृत्वा मामं वपुरपरिवृत्तेन मनसा शरीरार्थं शम्भो अपरमतिशङ्के वृतमभूत् यदेतत्तद्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्यामानम्रं कुटिलशशिचूडालमकुटं जगत्सूते